श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः अथ दशमोऽध्यायः पत्तावद् अध्यायं पडैप्पिन् 10 वगैगळ विदुर उवाच अन्तर्हिते भगवती ब्रह्मालोकपितामहः प्रजा ससर्ज कथिता दैहिकीर्मानसीर्विभुः ये च मे भगवन् पृष्टास्त्वय्यर्था बहुवित्तम तान् वदस्वानुपूर्व्येन चिन्तिनः सर्वसंशयान् सूत उवाच एवं सञ्चोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतः प्रत्याहतान् प्रश्नान् हृदि स्थानथ भार्गव मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यदाह भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्भश्च तत्काल कृतवीर्येण कम्पितं तपसा हेदमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलो न्यपाद्वायुं सहाम्भसा तद्विलोक्य वियद्व्यापी पुष्करं यदधिष्ठितम् अनेन लोकान् प्राग्लीनान् कल्पितास्मीत्य चिन्तयत् पद्मकोशं तदाविश्य भगवत्कर्मचोदितः एकं व्यपाङ्क्षिदुरुता त्रिधा भाव्यं द्विसप्तधा एतावाञ्जीवलोकस्य संस्थाभेतः समाहृतः धर्मस्य ह्यनिमित्तस्य विपाकः परमेष्यसौ विदुर उवाच यदा बहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयन प्रभो मैत्रेय उवाच गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तत् उपादानम् आत्मानं लीलया सृजत् विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेनाव्यक्तमूर्तिना यतेदानीं तथाग्रे च पश्चादभ्येददीदृशम् सर्गो नवविधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधः प्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वहमो यत्र द्रव्यज्ञानक्रियोदयः भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ ऐन्द्रियः सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पञ्चमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्त्वबुद्धिकृतप्रभो षडिमे प्राकृता सर्गा वैकृतानपि मे शृणु रजो भाजो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधस्तस्तु शांचयः वनस्पति औषधिलता त्वक्सारा विरुधो द्रुमाः उत्स्रोदसस्तमः प्राया अन्तःस्पर्शा विशेषिणः तिरश्चामष्टमः सर्गः सोऽष्टाविंशद्विधो मतः अवितो भूरितमसो घ्राणज्ञाहृत्य वेदिनः गौरजो महिषः कृष्णः सूकरो गवयोरुरुः विषपाः पशवश्चेमे अविरुष्ट्रश्च सतम खरोश्वो अश्वतरो गौरः
सरभश्च मरीतता एते चैकशपाः क्षक्तः शृणु पञ्चनकान् पशून् श्वाश्रुगालो वृको व्याघ्रो मार्जारशशल्लकौ सिंहः कपिर्गजः कूर्मो गोधा च मकरादयः कङ्गकृत्रवटश्येन भासभल्लूकबर्हिणः हंससारसचक्राह्व काकोलूकादयः खगाः अर्वाक्स्रोतस्तु नवमः क्षक्तरेकविधो नृणां रजोदिकाः कर्मपराः दुःखे च सुखमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सत्तम वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधो विबुधाः पितरोऽसुराः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्यात्राः किन्नरादयः दशैते विदुराख्याताः सर्गास्ते विश्वश्रुकृताः अतः परं प्रवक्ष्यामि वंशान्मन्वन्तराणि च एवं रजः प्लुतः स्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः। हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।